अहं ददामि द्रविणम् अविस्मते सुप्राप्य यजमानाय सुन्नते अहं राष्ट्रे संगमने वसूनां चिकित्सि प्रथमा यज्ञेनामं तां मा देवाभ्यदधुः पुत्राः पुरिस्तात्रं भूय्या वेशयन्तीम् मया सह अन्नमत्ति यो विपश्यति यः प्राणीति हीयं शृणोत्युक्तम् अमन्त भूमान्त उपस्थीयन्ति श्रुतिश्रुतश्रुद्धेवन्ते वदामि अहम् एव स्वयम् इदं वदामि ज्येष्ठं देवे विभूतमानुषेभ्ये यं कामयितं तमोग्रं कृशोमि तं ब्रह्माणं तं रोषिं तं सुमेधाम् अहं रुद्राय धनुरादनोमि ब्रह्मद्वीषे सरदेहन्तः भाव अहं जनाय समदं प्रोणम्यहं द्यावा पृथिवी आविवेश अहं सूर्यपितरस्य मूर्धन् मम योनिरूपसु अन्तसमुद्रे ततो भीतिष्ठि भुवनानु विश्वे तामं द्यं भस्मावोपसुस्वामि अहम् एव वात इव प्रवम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यो तावती महेना सम्बभूव ॐ देवी प्रपन्नादिहरिप्रसीद प्रसीद माता जगतोऽक्षरस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वम् ईश्वरी देवी रोदरस्य आधारभूता जगतः त्वमेका महेश्वरूपेण यतः स्थितासि अपां स्वरूपः स्थितयो त्वयि एतद् आप्यायते कृष्णम् अलङ्घ्य वीर्यम् त्वं वैष्णवी शक्तिः अनन्तवीर्या विश्वस्य बीजं परमासि मया सम्मोहितं देवि समस्तं यदा त्वं वै प्रसन्ना भुवि मुक्तिं हेतु विद्या समस्ताः तव देवि भेदाः श्रेयः समस्ताः सकला जगत्सु त्वयैकया पूरितम् अम्भैतत् काते स्तुते स्तव्यपरो परोक्ते सर्वभूत यदा देवी भुक्ति मुक्तिप्रदायिनी त्वं स्तुता सुतैका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमस्तुते कलाकस्थादिरूपेण परिणामप्रदायिनी विश्वस्य उपरोक्तौ शक्तिः नारायणी नमस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते सृष्टिस्थितिविनाशानं शक्तिः भूते सनातनी गुणाश्रये गुणमयी नारायणी नमस्तुते शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्ति हरे देवी नारायणी नमस्तुते हंसयुक्तविमानस्ते ब्रह्माणि रूपधारिणी स्वयं कौमारङ्क्यैके देवी नारायणी नमस्तुते त्रिशूलचन्द्रायधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमस्तुते मयूरकुक्कुटब्रूते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणी नमस्तुते शङ्खः चक्र गदा सार्ङ्ग गृहीत परमायुधे प्रसीद वैष्णवीरूपे नारायणी नमस्तुते गृहीत उग्र महाचक्रे दंष्ट उद्धृतवसुन्धरे वराहरूपिणी शिवे नारायणी नमस्तुते नृसिंहरूपेण उग्रेण दैत्यानुकृतोद्यमे त्रैलोक्यत्राणसहिते नारायणी नमस्तुते किरीटिनि महावज्र सहस्रनयनोज्ज्वले वृत्रप्राणहरे इन्द्रे नारायणी नमस्तुते शिवदूते स्वरूपेण हत दैत्यमहाबले घोररूपे महावणे नारायणी नमस्तुते दंष्ट्राकराळवदने क्षीरोमालाविभूषणे चामुण्डे मुण्डमाधने नारायणी नमस्तुते लक्ष्मी लज्जी महाविद्ये श्रद्धे पुष्टि स्वधे ध्रुवे महाराज
नारायणी नमस्तुते मेधे सरस्वती वारी भूति वाभ्रविवामहे नियति त्वं प्रजीदेशे नारायणी नमस्तुते सर्वस्वरूपे सर्वस्ये सर्वशक्ति समान्विते भयेभ्यः त्राहि नो देवी दुर्गे देवी नमस्तुते एतत्ते वदनं सव्यं लोचनत्रयभूषितं पातु न सर्वभूतेभ्यः कात्यायनी नमस्तुते ज्वालाकराळम् अत्युग्रम् अशेषा असुरं सुदनं त्रिशूलं पातु नो भीति भद्रकाली नमस्तुते ॐ देवी एकाग्र आसीत् स एव जगदण्ड आसृजत् कामकलेति विज्ञायते तस्य एव ब्रह्मा अजीजनत् विष्णुः अजीजनत् रुद्रः अजीजनत् सर्वे मरुद्गणा अजीजनत् सर्वे शाक्तम् अजीजनत् अंडजं स्वेदजं ऊर्ध्विजं जरायुजं यत् किञ्चित् तत् प्राणिस्थावरं जङ्गमं मानुष्यम् अजीजनात् स एषा पराशक्तिः स एषा सम्भवी विद्या स एव पुरः त्रयं शरीरत्रयं व्याप्य बहिः अन्तः अवभासयन्ति महात्रिपुरसुन्दरी वै प्रदाजीति शरीरत्रयं व्याप्य बहिः अन्तः अवभासयन्ति स एव आत्मा तथा अन्यत् आधात्यम् अन्यात्मा अतः एषा ब्रह्म संवेदि भावकलां विनिर्मुक्ता चित् आद्या अद्वितीय ब्रह्म संवेदि सच्चिदानन्दलहरी बहिः अन्तः अनुप्रविश्य विनिर्मुक्ता चित् आत्म्यः स्वयम् एक एव विभाति यत् अस्ति सन्मात्रं यत् विभाति चित्मात्रं यत् प्रियम् आनन्दम् तत् एतत् सर्वाकारा महात्रिपुरसुन्दरी त्वं चाहं च सर्वं विश्वं सर्वदेवता इतरत् सर्वं परब्रह्म पञ्चरूप परित्यागात् अश्वरूप प्राणतः अधिष्ठानं परं तत्त्वम् एकं सत् चित्यते महत् इति प्रज्ञानं ब्रह्म इति वा अहं ब्रह्म अस्मि इति वा तत्त्वम् एकः सत् चित्यते इति वा भाष्यते तत् त्वम् असि इति एव सम्भाष्यते अयम् आत्मा ब्रह्म इति वा ब्रह्म एव अहम् अस्मि इति वा या भाष्यते स एष षोडशी श्रीविद्याः बालम्बिकेति बगलेति अस्मि वा इति वा मातङ्गिनी स्वयं परकल्याणी इति भुवनेश्वरी इति वा सूगी श्यामल इति वा प्रति अङ्गीरा धूमावती सावित्री सरस्वती ब्रह्मानन्दकला इति रोचः आश्चर्यपरमे व्योमन् यस्मिन् देवा अधिविश्वे निषेधुः या सरस्वती या श्रीः या गौरी या प्रकृतिः या विद्या त्वयि एतद्धार्यते विश्वं त्वयि एतत् श्रूयते जगत् त्वयि एतत् पाल्यते देवी त्वमस्यन्नेत सर्वदा या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः ॐ नमस्ते अस्तु भगवति दुर्गायै ज्ञानायै स्वाध्यायै कान्तायै नित्यायै शोभायै कल्पायै रुद्रायै ज्येष्ठायै सत्यायै ॐ नारायणायै नमो नमः ॐ कात्यायन्यै विद्महे कन्याकुमारी धीमहि तन्नो देवी प्रचोदयात् ॐ मातृदेवीभ्यो नमो नमः समस्तलोका